नमस्कारः सर्वेभ्यः मित्राणि पश्यन्तु मम हस्ते किम् अस्ति इति आम् लवङ्गम् अद्य अहं लवङ्गस्य एकम् अद्भुतरहस्यं वदिष्यामि वयं सर्वे जानीमः एव यत् लवङ्गं पाके रुचिवर्धनार्थम् उपयुज्यते इति किन्तु एतत् रुचिमात्रे सीमितं नास्ति आरोग्यदृष्ट्या अपि बहु उपकारकम् अस्ति आम् मित्राणि लवङ्गे पूतिनाशनगुणः एण्टिसेप्टिक् प्रापर्टी भवति अतः एव प्रतिकूलान् सूक्ष्मजीविनः एण्टिबैक्टीरिया मारयितुं शक्नोति अस्माकं दन्तफेनकेषु अपि एतस्य अंशम् अस्ति दन्तवेदनायाः तु लवङ्गं रामबाणमेव एतत् सर्वं भवन्तः जानन्ति एव अधुना मया उच्यमानम् अस्ति लवङ्गस्य अद्भुतरहस्यम् एतेन भवतां सौन्दर्यं वर्धते कथम् इदम् इति विस्मिताः किम् आगच्छन्तु एतेन किं करणीयम् इति कथयामि एकस्मिन् पात्रे 10-12 लवङ्गानि स्वीकुर्वन्तु एकचषकपरिमितं जलं संयोज्य चुल्ल्यां संस्थाप्य सम्यक् क्वथयन्तु जलस्य वर्णपरिवर्तनम् अवलोकयितुं शक्नुमः इतोपि किञ्चित् क्वथयन्तु जलस्य वर्णः गाढः भवति इदानीं चुल्ल्याः अवतार्य अधः स्थापयन्तु जलं शीतलं भवति ततः उन्नतकरण्डे शोधयित्वा स्थापयन्तु अधुना अस्माकं लवङ्गजलं सिद्धम् रात्रौ शयनात् पूर्वम् एकचमसपरिमितं लवङ्गजलं हस्ते स्वीकृत्य एकं बिन्दुं नारिकेलतैलं संयोज्य मुखे लेपनं कुर्वन्तु प्रातः मुखं क्षालयन्तु मुखस्य त्वचि भेदं भवन्तः एव अवगच्छन्ति मुखस्य क्लान्तता अपगच्छति मुखं चकास्ति सप्ताहे 2-3 एवं लेपनेन मुखस्योपरि विद्यमानाः पिटकाः कृष्णचिह्नानि च अपगच्छन्ति केवलस्य लवङ्गजलस्य लेपनेन मुखं ज्वलति अतः नारिकेलतैलस्य योजनं वरम् तर्हि कुतो विलम्बः इमां सरलां रहस्यचिकित्साम् अद्य एव आरभ्यन्ताम् धन्यवादाः